ज्ञानप्लवविदे वासुदेवाय नमः। मित्राणि नमः संस्कृताय। स्वागतमस्ति भवतां भवतीनां च गीता सन्देशं श्रोतुं। साम्प्रतं गीता सन्देशः श्रूयन्ताम्। पापिष्ठोऽपि तरेत् धीरः दुस्तरं पापसागरं ज्ञानोदुपेन सुलभं गीताचार्यमं भजे। पापिष्ठोऽपि ज्ञानी चेत् तादृशो धीमान् ज्ञानप्लवेन दुस्तरं पापसमुद्रं तरति। ज्ञानप्लवः अपि चेदपि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव विलीनं अन्तरिष्यसि। भोः अर्जुन, यदि त्वं सर्वपापेभ्योऽपि अधिकः पापी जात् चेदपि तानि सर्वाणि पापान्यपि आत्मज्ञाननामकेन प्लवेनैव सुलभरीत्या सन्तरणं करिष्यसि। मनुष्यस्य पापकरणमिति स्वाभाविकं भवति। मनुष्यस्य पापकरणम् इति स्वाभाविकं भवति। स्वस्वार्थेन अहंकार मम काराभ्य अन्येभ्यः हिंसां कुर्वन् असत्यम् अन्यायं वञ्चनादिकं च अनाचार दुराचरयोः मग्नः एषः भयानको मानवः। यत्किमपि करोति तेन क्रियमाणेभ्यः पापेभ्यः एतावती एतादृश एव नियमो वा न भवति। एवं पापीयानपि भगवतो सद्गुरोः कृपानुग्रहेण एषः मानवः आत्मज्ञानं प्राप्तवान् चेत् सः यशस्वी सञ्जातः। आत्मज्ञानमिति प्लवस्य सहाय्येन आत्मज्ञानम् इति प्लवस्य सहाय्येन एतं भयङ्करं पापसागरं मानवः तरत्येव। समुद्रः यावान् गभीरोऽस्ति चेदपि प्लवेन तरणं कर्तुं शक्यते ननु। एवं पापसागरोऽयं यावान् वा भयानकोऽस्ति चेदपि आत्मज्ञाननामकेन प्लवेन एतस्य तरणं सुलभतया शक्यते। अतः आत्मज्ञानं प्रापणीयं मित्राणि। आत्मज्ञाननामकेन प्लवेन एव एतस्य तरणम् अर्थात् पापसमुद्रं तरणम् आत्मज्ञाननामकेन एव प्लवेन सम्भवति। अतः आत्मज्ञानम् आवश्यकम्। मित्राणि, अत्रैव विरमामः। पुनः श्वः नूतनं गीता सन्देशं वयं पठामः। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।